आपादां तथैव अपद्वारणं तथा पुण्यदं वास्तं च दक्षिणे गन्धर्वारण्यं खड्गहस्तं पश्चिमे च घण्टावादनं उत्तरे आग्नेयामग्निवर्णं च दैत्ये च दिगम्बरं वायव्यं सर्वभूतं च वैशाल्यं तथैवं पूर्वाभ्यचरणे समातले रोदनमुदुपीनं एवं गणेशेषु खण्डेषु तथैव रुद्रमं दुष्टमेत्यस्य दौदनस्य दिवाकरम् शिवम् अग्रवर्णस्य नासिकायाम् प्राणान्तरिक्षाकाः कलतरम् युत्से पुराणतकम् असानामङ्गानि नासा मांसा सिनुमुकरान्ते तु करपृष्ठे दिगम्बरम्नाथाय आदिनाथाय मूर्धनि आनन्दपादपूर्वाय नाथाय च शिखासुत सिद्धसावरनाथाय कवच च विन्यसे सुतनाथाय पूजा अस्त्रं तैव प्रयोजय।